हरि ओम। हरि ओम। हरि ओम। हरि ओम। हरि ओम। मित्राणि श्रूयते चेत् इदानीं सर्वेषाम् अस्यां व्याख्यानमालायां स्वागतं व्याहरामि। नमो नमः। अद्य अस्मिन् व्याख्यानसत्रे भवतां समेषां भूयो भूयः स्वागतं व्याहृत्य अस्मिन् साम्प्रतिके काले यादृश संकटस्थितिः देशस्य विश्वस्य च पुरतः विद्यमाना अस्ति, तस्मिन् अवसरे सर्वतः मुख्यतया यः विषयः पुरतः आगच्छति सः अस्ति स्वास्थ्यम्। इदानीं कश्चित् मां दूरभाषया पृच्छति, महोदय भवान् स्वस्थः खलु? स्वस्थः। अहमपि पृच्छामि, भवान् अपि स्वस्थः खलु? अर्थात् सर्वे कुत्रचित् अस्वस्थताम् अनुभवन्तः, स्वस्थता विषये चिन्तयन्तः, परस्परं भावयन्तः वयं विचरामः। इदानीं तदाश्रित्य मम मनसि प्रश्नः आगतः यत् एतत् स्वास्थ्यं किम्? किञ्च स्वास्थ्यम् इति कथनेन जनाः किम् अवगच्छन्ति? तस्य कान् उपायान् जनाः दर्शयन्ति। अस्माभिरपि कोऽपि उपायः चिन्तितः चिन्त्यमानः वा अस्ति न वा इति अतः आश्रित्य एतत् विषयम् आश्रित्य संस्कृतेनापि स्वास्थ्यं कथं सुरक्षितुं शक्यते तदहं किञ्चित् एवमेव भिन्नतया किञ्चित् विचारयितुं प्रभवामि। तर्हि आदौ विचारयामः एतत् स्वास्थ्यं नाम किम्? सामान्यतः वैयाकरणान् पृच्छामः, ते वदन्ति साक्षादेव स्वस्थस्य भावः स्वास्थ्यम्, अधिकं किम्? पुनः एकः प्रश्नः आगच्छति, स्वस्थस्य भावः स्वास्थ्यं, तरुणस्य भावः तारुण्यं, करुणस्य भावः कारुण्यं, स्वस्थ शब्दात् शय्य प्रत्यये योजिते एकः शब्दः निष्पद्यते। केवलं शब्दमात्रं वा अथवा तत्र किञ्चित् तात्पर्यमस्ति? तर्हि स्वस्थः कः पुनः? यदि तात्पर्यं स्यात् स्वास्थ्ये शब्दे, तर्हि स्वस्थः नाम कः? तर्हि स्वस्थः इति विषये वाचस्पत्यं वदति, स्वेन स्वभावेन सुखेन तिष्ठति इति स्वस्थः। तत्रापि स्था धातुः कप्रत्यये कृते एषः शब्दः निष्पद्यते। अपरः अपि अर्थः सामान्यतः विचारे आगच्छति, स्वस्मिन् यः तिष्ठति स्वस्थः, यथा गृहस्थः तटस्थः तथैव स्वस्थः। तर्हि स्वस्थः कः इति विषये विमृशति। वाचस्पत्यं पुनः वदति, विना आयासेन सुखे अवस्थितः। विना आयासेन एतत् द्रष्टुं शक्यते। विना आयासेन सुखेन यः अवस्थितः यः सः स्वस्थः। विना आयासेन अवस्थातुं शक्यते। को वा अवतिष्ठेत आयासं?
कश्चिदपि आयासः प्रत्याशितः भवति खलु। तर्हि तद्विषये रजनीशः वदति, यदा वयं इन्द्रियाणां नेत्र कर्ण नासिका मुखादीनाम् अनुभवं न कुर्मः, ते सन्ति, न केवलं सन्ति, स्वकार्याणि सम्पादयन्ति एव तानि इन्द्रियाणि सन्ति, तद्विषये अस्माकम् अनुध्यानम् एव न भवति, तदा एव वयं स्वस्थः। तन्नाम यदा कदा वयं स्वस्थः इति वदामः, अहं स्वस्थः नाम मम इन्द्रियाणां उपयोगविषये मम अवधानमेव नास्ति। प्रतिकूलतायां सत्यां कदाचित् चिन्तयन्तः नेत्रे न केवलं स्तः, जागरित अवस्थायां निरन्तरं कार्यं एते कुर्वत्यौ स्तः, तद् वयं न अनुभवामः चेदपि इच्छायां सत्यां वा असत्यां वा नेत्रे तु कार्यं कुरुतः। किन्तु यदा नेत्रे किञ्चित् पतति, कश्चित् दोषः आपतति, कीटाणु संयोगः भवति, तस्मिन् वयम् अनुभवामः ओहो ते स्तः इति। कश्चित् पृच्छति अहो भवान् स्वस्थः तस्मै, तद् वयं किं वदामः? आम् महोदय स्वस्थः तु अस्मि, किन्तु मम नेत्रं पीडयति, तन्नाम अहं पूर्णतः स्वस्थः नास्मि। कश्चित् किमपि कटुवचनं कदाचित् वदति अथवा अनुकूल न सम्पाद्यते, मनः तत्र प्रातिकूल्यम् अनुभवति, तर्हि मनसि कष्टं, मनः अपि इन्द्रियम्। अतः इन्द्रियस्य तत्र बोधः, मनसि कष्टम् अर्थात् मनः अस्ति इति बोधः तदा भवति, तन्नाम तदेव अस्वास्थ्यम् इति एकः विमर्शः। वैयक्तिकं स्वास्थ्यम्। इदानीं जगतः किं स्वास्थ्यम्? इदानीम् अद्य जगत् अस्वस्थ, सर्वे जानीमः, सर्वे आतङ्किताः भयभीताः, कुत्रचित् गमनागमने अवसरः नास्ति, बाधा अस्ति, लाक्डौन् चलति, तत्सर्वं बहु किमपि कष्टं। जगत् तु स्वस्थं नास्ति, सम्पूर्णः संसारः अस्वस्थः इव प्रतिभाति। तर्हि जगतः स्वास्थ्यविषये दुर्गा सप्तशत्यां दैत्यस्य वधानन्तरं तत्र लिखितमस्ति, ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत् स्वास्थ्यम् अतीवाप निर्मलं चा भवन्नभः इति एतत् लिखितमस्ति। ततः प्रसन्नम् हते तस्मिन् दुरात्मनि जगत् स्वास्थ्यम् अतीवाप निर्मलं भवन्नभः। तन्नाम यदा जगति सर्वेपि शान्त्या वायोः सेवनं कुर्वन्ति, परस्परं मिलन्ति, स्वाभाविकतया व्यवहरन्ति, तदा एव जगतः स्वास्थ्यम् अस्ति, जगत् स्वस्थम् अस्ति। अन्यथा तथा इदानीं चलति, एतस्य दैत्यस्य कोरोना नामक दैत्यस्य प्रभावकारणेन सर्वत्र अस्वास्थ्यं व्याप्तम् अस्ति। तस्य निरायोगः कोऽपि प्रयासः क्रियमाणः अस्ति, तत्तु अस्ति एव, किन्तु न अनुभूयते। इदानीम् एतस्मिन् विषये किञ्चित् अग्रे गच्छामः।
तर्हि स्वस्थता विषये अस्माकं वैयक्तिकजीवने वैयक्तिकशरीरे स्वस्थता विषये चिन्तयामः। तस्मिन् प्रसङ्गे एकः विषयः मम पुरतः आगतः। शान्तिनिकेतने बङ्गप्रान्ते गुरुदेव श्री रवीन्द्रनाथ ठाकुरस्य आश्रमे, निकेतनाख्ये आश्रमे, तस्य पितस्य आत्मबोध प्राप्ति स्थले एका पंक्तिः लिखिता अस्ति। सा अस्ति, तिनि मने शांति आत्मार आनंद। अर्थात प्राणानां मनसि मनसः शान्तिः किंच आत्मनः आनन्दः सर्वम् आहत्य त्रिविध रूपवान् परमेश्वरः। अर्थात मम प्राणाः तृप्तः, मनः शान्तम्, आत्मनि अनुभवः अस्ति चेत् ईश्वरः अस्ति, ईश्वरः तथा करोति, कारयति च। किन्तु वयम् अर्थात एकस्मिन् आधारे एतत् शरीरे एते त्रयः स्थूलतया, इतोपि इन्द्रियाणां प्राणाः इति कथनेन पुनः अवयवाः तानि मनः इति कथनेन इन्द्रियाणाम् अपि ग्रहणं कर्तुं शक्यते। स्थूलतया एते त्रयाणां समाने अस्मिन् आधारे अवस्थितिः। तर्हि तत्र किं किं भवति? एक प्राणानां तृप्तये साधनक्षते, तेन साधनेन मनसः तृप्तिः न, मनसः शान्तिः न भवति। असना पिपासा निराकरणेन शारीरिक तृप्तिः, प्राणानां तृप्तिः भवेत् नाम मनसः मनोनुकूल परिस्थितेः उत्पादनम्। आत्मनः आनन्दस्य कृते आनन्देन सह आत्मनः संयोगः, स्थूलतया दार्शनिकरीत्या न। एतदर्थम् अस्माकं दर्शनशास्त्रे अन्नमय, प्राणमय, मनोमय, विज्ञानमय, आनंदमय इति कोशाः अपि परिकल्पिताः। एतस्मिन् एव शरीरे मानवे एते कोशाः भवन्ति। तस्य पर्यायः यः अस्ति भवद्भिः ज्ञायते एव, तदर्थं तस्मिन् अग्रे न गच्छामि। किन्तु एतत् तु अवगच्छामः एव। एतेषां त्रयाणां स्थूलतया त्रयः गृह्यन्ते नाम इदानीं प्राणाः, मनः, आत्मा च, तथा तत्र शान्तिनिकेतने लिखितम् अस्ति। एकस्मिन् एव आधारे शरीरे अवस्थानं, भिन्न भिन्न रीत्या तेषां तत्तत् तृप्ति, शान्ति, आनन्द अवाप्तिः। हनुमान चालीसा वयं जानीमः एव। हनुमान चालीसा अत्र मनसः प्राणानां तृप्तिः, मनसः शान्तिः, आत्मनश्च आनन्दः एव परमेश्वरः शान्तिनिकेतने लिखितम् अस्ति। इदानीं हनुमान चालीसायां किं लिखिति? बलबुद्धि विद्या देहु मोहि हरहु कलेश विकार। हनुमान चालीसा तत्र मंगल प्रसंगे बलबुद्धि विद्या देहु मोहि प्रार्थना क्रियते। बलस्य, बुद्धेश्च, विद्यायाश्च। बलं प्राप्यते भोजन, अशन इत्यादि ग्रहणेन। शारीरिकं बलं, शारीरिकी तृप्तिः, प्राणानां तृप्तिः। तादृशं बलं मयि स्यात्
येन मम प्राणाः तृप्ताः भवेयुः। किन्तु केवलं बलेन एव तृप्तिः सर्वं किमपि समाधेयम् अस्ति वा? न। तदर्थं पुनः मनसः अपि शान्तिः अपेक्षिता। तदर्थं बलेन बलस्य अभिवृद्धये यत् अपेक्षितं तेन एव मनसः शान्तिः भविष्यति, तत्र प्रमाणं नास्ति। मनसः शान्तिः भवति चेत् आत्मा चैतन्यस्तरः चेतनास्तरः विकसितः भवति चेत् आनन्दमयकोशम् आगत्य कश्चित् आनन्दम् अनुभवति। आनन्दाधि एतानि भूतानि इति वैदिकसिद्धान्तः। तर्हि एतस्मिन् विषये अस्माकं परंपरया संस्कृतसाहित्ये संस्कृतवाङ्मये स्वास्थ्य अवाप्तये इदानीं सामान्यतः जनाः स्वास्थ्यं नाम केवलं शारीरिकं स्वास्थ्यम् इति अवगच्छन्ति। इदानीं यथा विशिष्टतया शरीरे प्रविशति कीटाणुः एवं करोति एवं नाशयति एवं मारयति इति तादृश विचारं विमर्शं श्रुत्वा कदाचित् अस्माकं वयं चिन्तयामः केवलं शारीरिकं स्वास्थ्यमेव पर्याप्तं, तथा न। तथापि शारीरिकस्वास्थ्य विषये अपि अस्माकं तु विशिष्टतया एकं शास्त्रमेव निर्मितम्। एकः वेदः अस्ति, आयुर्वेदः। आयुषः ज्ञानम्, आयुषः रक्षणं संवर्धनं, तस्मिन् विषये एकः विशिष्टः ज्ञाननिधिः अस्माकं पुरतः इदानीम् अखिलं विश्वं तद् अनुभवति यत् आयुर्वेदे यानि तत्त्वानि सन्ति तेषां प्रयोगः क्रियते चेत् सर्वदा स्वस्थता भवति। वयं एतन् मन्त्रं पठामः, पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतं। तर्हि कीदृशी प्रार्थना एषा? शरदः शतं यावत् जिजीविषेत् शतं क्षमाः कुर्वन्नेवेह कर्माणि जिजीविषेत् शतं क्षमाः इति अस्मदीया प्रार्थना। कर्म किंच आयुः शतायुः सर्वः कोऽपि शतायुः भवेत्, किन्तु केवलं शतायुषा एव न। पश्येम तादृशस्थितौ अपि सम्यक् दृष्टिः भवेत्, सम्यक् श्रुतिः भवेत्, सम्यक् वचन प्रवृत्तिः भवेत्। तादृश स्वस्थता स्थातुम् अस्माकं प्रार्थना प्रवर्तते। शारीरिक विषये एतत् अस्माकम् अनुध्यातम् अस्ति पूर्वं, किंच कोरुक् इति एकः अतीव रोचकः प्रसंगः कदाचित् अस्माभिः ज्ञायेत। एकः प्रश्नः आगतः, कोरुक् कः अरुक्? रोगहीनः तन्नाम अरुग्णः कः? कः स्वस्थः? शारीरिक दृष्ट्या कः स्वस्थः नाम? केवलं भोजन विषये तत्र उक्तमस्ति। उत्तरमस्ति हितभुक् मितभुक् ऋतभुक्। हितभुक् मितभुक् ऋतभुक् अर्थात हितकरं जह भुंक्ते आयुर्घृतं दुग्धं दधि इत्यादि हितकरम्। इदानीं किं जातं? वयं भक्षाभक्ष भेद विमर्शं परित्यज्य सर्वं किमपि भक्षितं
अस्माभिरेव मनुष्यैः हितं वा अहितं वा पुनः हितं तेन कारणेन यः परिणामः आगतः इदानीं तेन परिणामेन अखिलं विश्वं त्राहि मां क्रन्दनं कुर्वन् अस्ति। तर्हि हितभुक् आदिम प्रसंगः शारीरिक स्वास्थ्य रक्षणाय हितं भुङ्क्ते। किं हितकरं मनुष्य जीवनस्य कृते तद्विषये सावधानाः भवामः। तेन सह केवलं हितभुक् कश्चित् अस्ति चेत् हितं इति मत्वा पर्याप्तम् अधिकाधिकं घृतं पिबति घृतं भुङ्क्ते चेत् अग्रे गत्वा पुनः कोलेस्ट्राल् इत्यादिकं हृदय बहु किमपि प्रवर्तते। अतः हितभुक् इत्यनेन सह मितभुक् अपि स्यात्। मितं भुङ्क्ते परिमितं सीमितं तद्दृष्ट्वा विवेचनपूर्वकम् एव भुङ्क्ते। किञ्च हितं चेदपि मितं चेदपि ऋतमपि स्यात्। इदानीं भक्षाभक्षप्रसङ्गे कमपि नियम प्रसङ्गः नास्ति। कदाचित् यथेच्छं पर्युषितं बहु अपक्वं अर्धपक्वं विपक्वं किमपि तत् अनृतम् अस्ति। ऋतं नाम यत् सद्यः भोक्तव्यं स्वीकर्तुं योग्यं तत् परिहाय यथा कथमपि यत्र कुत्रापि यत् फास्ट फूड अस्ति एतत् सर्वम् अस्ति एतेन कारणेन अपि बहु अस्वास्थ्य प्रवर्तते। अतः एतस्मिन् विषये कोरुक् मंत्रवत् हितभुक् मितभुक् ऋतभुक् इति कथनद्वारा अस्माकं ऋषिभिः बहु सूक्ष्मतया एकः उपायः कथितः अस्ति। भोजन विषये नियमनम् अस्ति संयमनम् अस्ति चेत् स्वास्थ्यम् अवाप्यते एव। इदानीम् आयुर्वेद चरकसंहितायां शारीरस्थाने 6 अध्याये चरक ऋषिणा स्वस्थवृत्तम् इति विशिष्टतया एकः प्रसंगः बहु विस्तरेण एव परिणतम् अस्ति। कथं वयं स्वस्था भवामः। आंग्लभाषा उच्यते प्रिवेन्शन इज बेटर देन क्योर। कथं स्वस्थतया तत्र योगा आसनं प्राणायामः इति दैनन्दिन जीवने कथं स्वास्थ्यं रक्षणीयं। कश्चित् तथा धर्मो रक्षति रक्षितः एव धर्मः रक्षति। यदा वयं स्वस्था भवामः तर्हि खलु अपरस्य स्वस्थताम् आनेतुं प्रयतिष्यामहे। महाकविना कालिदासेन शरीरम् आद्यं खलु धर्म साधनम्। यत्किमपि यः कोऽपि धर्मः साधयितुम् इष्यते तस्य तु आदिमं साधनं शरीरमेव। अतः शरीरं तु रक्षणीयं। तद्विषये अस्माकं प्रवृत्तयः विभिन्नाः उपायाः सन्ति एव। वयं जानीमः भारतस्य विशिष्ट सर्वेषु अपि पूजाविधिषु पंचामृतम् अमृतम् इति नाम्ना पंचपदार्थाः व्यवह्रियन्ते। गोदुग्धं गोदधि गोघृतं गुडः मधु च एतानि अमृतानि इति नाम किम्। यथा अमृतपान कारणेन देवाः अमराः इति कथ्यन्ते तद्वत् एतादृश पदार्थ सेवनेन वयं अमरवत् तत् अर्थात् भूत्वा
स्वस्य कल्याणं परिवारस्य समाजस्य राष्ट्रस्य विश्वस्य च कल्याणं साधयितुं शक्नुमः। तादृशाः पदार्थाः सेव्याः नो इतरे पदार्थाः इति संक्षेपेण व्यवहार प्रत्येकस्मिन् पूजाविधौ पञ्चामृतं पञ्चगव्यमपि तथैव। पञ्चगव्येषु अपि गोमयं गोमूत्रं गोदधि गोघृतं पुनः तत् मन्ये मधु इति पञ्चगव्येषु अपि एतादृशचिन्तनं प्रभवति। अर्थात् शारीरिकस्वास्थ्यविषये प्रथमसाधनतया शरीरस्य करणीयम् इति मत्वा शास्त्रकाराः विद्वांसः प्रवर्तिताः सन्ति। इदानीम् अखिले विश्वस्मिन् हरिद्रा तुलसीदलं पुनः आर्द्रकम् इति एतेषु विषयेषु अपि महान् प्रसङ्गः प्रसरन् अस्ति। एतादृश हर्बल् मेडिसिन् सर्वेषां कृते इदानीम् उपयोगी अस्ति। इदानीं भिन्न एतत् विशिष्टकारणेन इदानीं तस्मिन् विषये अधिकजागरूकता अस्ति इति सर्वे वयं जानीमः। इदानीं मानसिकं स्वास्थ्यं पश्यामः। प्राणानां तृप्तिः तु तथा संक्षेपेण सूत्रेण वा अथवा सम्पूर्णशास्त्र अध्ययनेन उपचारात् प्रागेव शरीररक्षणं स्वास्थ्यरक्षणं कथं कर्तुं प्रभवामः तादृशः उपायः प्रातः कालतः आरभ्य जीवनशैली कीदृशी भवेत्, उपासना योगः इत्यादि विषये इदानीं मानसिक स्वास्थ्य विषये किंचित् पश्यामः। मनसः शान्तिः, मनसः भोगः, तस्मिन् विषये अग्रे गमनात् प्राक् कांश्चन शब्दान् पश्यामः। स्वस्थ स्वशब्दः तत्र अस्ति। स्वशब्दः केवलम् अस्मिन् शब्दे एव अस्ति विशिष्टतया इति न। अस्माकं शास्त्रेषु स्वाध्यायः स्वाध्यायः स्वधर्मः स्वकर्म स्वभावः इति एतेषु अपि प्रयुज्यमानेषु स्वशब्देषु स्वशब्दः एकः एव। स्वम् अज्ञातिधनाख्यायां स्वशब्दः एकः। एतेषु अपि शब्देषु सः प्रयुज्यते। तत्र किं वैशिष्ट्यमिति एतस्मिन् विषये अपि बहु अनुध्यानपूर्वकं विमृष्टमस्ति। तद् विमृश्यते चेत् एतेषां प्रयोगद्वारा एव स्वस्थता आगमिष्यति। एतं प्रयोगं पश्यामः। स्वाध्यायान् मा प्रमदः, स्वाध्याय प्रवचनाभ्यां मा प्रमदितव्यम् इति वैदिकं वचः। किंच ततः परं श्रेयान् स्वधर्मो विगुणः, स्वधर्मः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् कर्तव्यबोधः निष्ठापूर्वकं आजीवनं सर्वे अपि धर्मः पालनीयाः स्वधर्मरूपेण कर्तव्यरूपेण कर्मरूपेण कर्तव्यकर्मरूपेण। स्वभावः द्वितीयमपि उक्तमस्ति। स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् श्रीमद्भगवद्गीतायां।
स्वभाव नियतं कर्म जह सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारंभा हि दोषेण धूमेनाग्निरिवावृताः। स्वभाव नियतं कर्म जह स्वभाव नियतं कर्म यत् अस्ति स्वभाव पूर्वकं यत्र यथा गुणस्य स्वभावः गुणस्य गुणः चीनी शर्करातः भिन्नः भवति चेत् गुणः उत्तमः शर्करा अनुत्तमा तत् न, अथवा शर्करा उत्तमा गुणः अनुत्तमः इति न, गुणः शर्करातः भिन्नः, इट इज ओनली डिफरेंट, एषः भिन्नः, भिन्न स्वभाव युक्त सर्वेषामपि स्वभावः मनसः वृत्तिः आहार्यता कारणे अथवा संस्कारवशात् यः स्वभावः भवति तादृश स्वभावेन नियतः जे गुणाः तान् जे आचरन्ति ते किल्बिषं न आप्नुवन्ति, कुर्वन् नाप्नोति किल्बिषं स्वभाव नियतं कर्म कुर्वन्ति जे। किंच स्वकर्म स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मणा तम अभ्यर्च्य सिद्धिं विन्दति मानवः। तम परमेश्वरं स्वकर्मणा अपरस्य सामान्यतः किं भवति कुत्र कष्टम् आगच्छति अस्वास्थ्यम् आगच्छति अपरः किं करोति तस्य कर्म सम्पादयति तस्य निष्ठा नास्ति तस्य उचितः उपायः नास्ति अनुचित उपायं स्वीकरोति इति एतद् विमृश्य स्वकर्म त्यजति। स्वस्य किं कर्म आसीत् एकः साधुः आसीत् तस्य पुरतः एका वेश्या आसीत् एकस्मिन् स्थले साधुः चिन्तयति या तु पतिता एव किं किं न करोति, वेश्या चिन्तयति एषः साधुः कियान् उत्तमः मम जीवनं व्यर्थम्, अतः उभयोः चिन्तनं स्वशरीरानुगुणं स्ववृत्त्यनुगुणं नास्ति। अन्तिमे एकस्मिन् दिने द्वयोः मृत्युः भवति, साधुः यमलोकं गच्छति सा वेश्या स्वर्गलोकं गच्छति। साधुः पृच्छति किमर्थम् अहं यमराजं लोकं प्रति अहम् आनीतः, अहं तु साधुः अस्मि। यमराजः दर्शयति पश्यतु अधः पृथिव्यां भवतः शरीरं चन्दनकाष्ठैः इदानीं दह्यते भवतः शिष्यैः, तस्याः शरीरं कोऽपि न पृच्छति, श्वानमृगालादिभिः भुज्यते, शरीरस्य एषा दशा अस्ति, किन्तु मनसि किम् आसीत् भवतः साधुः स्वभाव नियतं कर्म किम् आसीत् स्वकर्म किम् आसीत् कीदृशं चिन्तनं भवेत् स्ववृत्ति अनुगुणं चिन्तनं भवतः आसीत् किम् चिन्तनागुणं नानुगुणा परिणतिः मनसः शान्तिः परिणति सा तादृशी एव सा तद यद्यपि शरीरे आसीत् किन्तु तस्याः उत्तमम् आसीत् सर्वथा अनुतप्ता भूत्वा सा साधुचिन्तनं करोति स्म, भवान् असाधुचिन्तनं करोति स्म। एतेन कारणेन किं भवति किञ्चित् हाँ हाँ अस्तु सम्यक्। इदानीम् एतद् विषये शारीरिक मानसिक स्वास्थ्य विषये वयं विमर्शामः। अर्थात् कथं प्रवर्तामहे मनः कथं प्रवर्तेत तादृश आचरणं कथं स्यात् तस्मिन् विषये उच्यते।
इदानीं अग्रे कर्म स्वकर्म नियतम स्वकर्म स्वभाव नियतं कर्म कुर्वन् आपनोति किल्बिषम् स्वभाव नियतं कर्म कर्म विषय अभियुक्तम् अस्ति तत्रैव गीतायां कर्मणि कौशलम् एव योगः कौशलं कुशलता कर्मणि कुशलता एव योगः कर्मणि कुशलता कीदृशी भवेत् कुतः आयास्यति कथं वा भवेत् तत्र एकम् उदाहरणं दातुम् इच्छामि संक्षेपेण श्रीरामस्य आज्ञया श्री हनुमान् लङ्कापुरीं गतवान् तत्र भगवत्याः सीतायाः कृते श्रीरामस्य सन्देशम् अपि प्रापितवान् सफलतया ततः आगतवान् अपि किन्तु तत्र सारल्यं नासीत् बहु शत्रुराज्यमासीत् तस्य किमपि ज्ञानमेव नासीत् सीता कीदृशी अस्ति तदपि सोऽपि बोधः नासीत् बहु किमपि काठिन्यम् आसीत् तथापि सः सफलः जातः तस्य लक्ष्यं पूर्णं जातं तत्र कौशलम् एव प्रमाणं कीदृशं कौशलं तदेव योगः तदेव कौशलम् एव योगः इति कथयितुं शक्यते तर्हि कीदृशं कौशलं तस्मिन् विषये रामायणे सुन्दरकाण्डे लिखितमस्ति यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं स कर्मसु न सीदति यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं स कर्मसु न सीदति अर्थात एतेन क्रमेण यः कश्चिदपि जनः संसारे कर्मसु प्रवर्तते तस्य कुत्रापि कष्टं मानसिक पीडा न भविष्यति एव स सफलः भविष्यति न सीदति कदापि कः क्रमः क्रमः अस्ति धृतिः धैर्यं द्वितीयः क्रमः दृष्टिः लक्ष्यं मिशन् विजन् दृष्टिः तृतीयं मतिः बुद्धिः बुद्धेः प्रयोगः चतुर्थं दाक्ष्यं दक्षता क्षमता बलशालिता वा तादृशी क्षमता हनुमान् तथैव कृतवान् आसीत् धैर्यम् आदौ एव कर्मसु कौशलस्य प्रथमं सोपानं धैर्यं धृतिः स कदापि धृतिं न त्यक्तवान् द्वितीयं दृष्टिः तस्य लक्ष्यं स्पष्टमासीत् किं करणीयम् इति दौत्यं करणीयम् अतः मध्ये कुत्रचित् विश्रान्तिं न स्वीकृतवान् प्रलोभनं न स्वीकृतवान् तृतीयं मतिः बुद्धेः प्रयोगः यथा यथा आवश्यकता तथा तथा बुद्धेः प्रयोगः बुद्धिः कुत्रचित् लघुरूपं कुत्रचित् बृहत् रूपं सुरसा मुखे प्रवेशः पुनः निष्क्रमणम् एतत् सर्वं भवन्तः जानन्ति चतुर्थम् आसीत् दाक्ष्यं स तु अतुलितबलधाम आसीत् तथापि सः आदौ दक्षतां न दर्शितवान् सर्वं कार्यं सिद्धं भगवत्याः सीतायाः कृते सन्देशः प्रापितः तस्याः सन्देशः गृहीतः गमनकाले रावणस्य पार्श्वं गत्वा सर्वं किमपि दर्शितवान् उक्तवान् अहं तु दासानुदासः श्रीरामस्य मम शक्तिं पश्यतु इदानीं भगवतः कीदृशी शक्तिः तस्याः अनुमानं करोतु इदानीमपि समयः अस्ति दक्षताम् अन्तिमचक्रे अन्तिमसोपाने दर्शितवान् स तु आदौ कथयितुं शक्तवान् आसीत् गत्वा रावणस्य सभायां कि यत् सीतां ददातु अन्यथा एवं भविष्यति तथा न आदौ कार्यं सम्पाद्य आगतम् अतः एषः क्रमः कौशलं कर्मसु कौशलम् एषः क्रमः वाल्मीकिरामायणे कथितः अस्ति धृतिर्दृष्टिर्
मतिर्दाक्ष्यम् एतत् आगच्छति चेत् तत्र स्वाभाविकतया योगः भवति। तेन योगेन स्वकर्मणा तम अभ्यर्च्य सिद्धिं विन्दति मानवः इति वाक्यस्य अन्वर्थता सिद्ध्यति। महोदयाः, सेकेंड वर्ल्ड वार द्वितीय विश्वयुद्धे द्विचत्वारिंशत् उत्तर नवदश शतकात् आरभ्य पञ्चचत्वारिंशदुत्तर नवदश शतकं यावत् नाजी जनानाम् उत्पीडनगृहे कारागृहे पतिताः लक्षशः जनाः आसन्। तेषु एकः आसीत् विक्टर एम फ्रांक। वर्षत्रयं यातनागृहेषु, तस्य तु बहु मार्मिकं विवरणमस्ति। सहस्रशः मृताः। तस्य पुरतः एव तस्य अन्तःसत्त्वा पत्नी, पितरौ, भ्राता सर्वे मृताः, किन्तु सः जीवितः। ततः निर्गतः 46 वर्षे एकं पुस्तकं तेन लिखितं। स मनोविज्ञानी आसीत्। मैन्स सर्च फॉर मीनिंग। मैन्स सर्च फॉर मीनिंग। मनुष्यः यत् अन्विष्यति सः तत् लक्ष्यं सुखप्राप्तिः न मनुष्यस्य। तस्य कथनं मनुष्यस्य सुखप्राप्तिः न, मनुष्यस्य सार्थकं लक्ष्यं अधिगन्तुं लक्ष्यं भवति चेत् सः जीवति। अर्थात् सः आदिदिवसतः आरभ्य चिन्तितवान् आसीत्, मया जीवितव्यं, स्थातव्यम् एव। जनाः अपरे किं चिन्तितवन्तः? कदाचित् नाजी जनानाम् अनुकम्पा भविष्यति, एतस्मिन् दिवसे अस्माकं मुक्तिः भविष्यति। तत्र बहु विस्तरेण तेन वर्णनं कृतमस्ति। तत्र लिखति, यथा उदाहरणं क्रिस्मस् आगच्छति, तस्मिन् समये एते स्व अनुकम्पावशतः अस्मभ्यं मुक्तिं दास्यन्ति इति मत्वा ते प्रतीक्षां कुर्वन्तः आसन्। क्रिस्मस् अपि गतं, दिवसः गतः, ते मृताः। कारणं तेषां सुखप्राप्तिः एव अभीष्टा आसीत्। सार्थकलक्ष्यम् आश्रित्य ते न जीवन्ति स्म। मया एवमेव करणीयम्, एवमेव कथमपि जीवितव्यम् इति तादृशधारणा येषां नासीत्, सहस्रशः जनाः मृताः। स लिखति, मैन सर्च फॉर मीनिंग। कथं जीवने सार्थकं भावात्मकं जीवनं कथं जीवितव्यम्। पॉजिटिविटी, भावात्मकता एव आधारः भवेत् चेत् जीवनं सार्थकं भवेत्, लक्ष्यं निश्चितं भवेत्। तदाश्रित्य एव जीवनस्य सार्थक्यं कोऽपि साधयितुं शक्नुयात्। इदानीं गतचक्रे अस्माकं माननीय प्रधानमन्त्री महोदयः उत्साहविषयम् उक्तवान् आसीत्। भवद्भिः श्रुतं स्यादेव, सर्वे वयं श्रुतवन्तः। उत्साहः कथं जीवने महत्त्वपूर्णः प्रसङ्गः, कथं मानसिकबलं ददाति उत्साहः, तेन यत् कथितम् आसीत्, साक्षात् एषः श्लोकः कथितः। उत्साहो बलवान् आर्य, नास्ति उत्साहात् परं बलं, सोत्साहस्य च हि लोकेषु न किञ्चिदपि दुर्लभम्। साक्षात् एतद् वाल्मीकिरामायणे किष्किन्धाकाण्डे उक्तमस्ति। सा स्पष्टतया न किञ्चिदपि दुर्लभम्। एतेन यत् स्वास्थ्यं लभाप्यते, मानसिकं स्वास्थ्यं, यत् गौरवं स्वास्थ्यम् लभ्यते, तेन किमपि दुर्लभं न भवति इति दार्ढ्येन वदति आदिकविः। उत्साहः बलवान् लोके, उत्साहः बलवान् लोके। तर्हि तादृश उत्साह प्रदर्शन, उत्साहपूर्वकं ये जीवन्ति, तेषां तु एवं स्वास्थ्यम् अवाप्यते तैः। किञ्च
अग्रे अपि उच्यते तत्र गीतायां तर्हि कः मानसं तपः किं? मानसं तपः नाम मनः प्रसादः सौम्यत्वं मौनम् आत्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसम् उच्यते। एतत् मानसं तपः। शारीरं तपः भिन्नं, मानसं तपः मनः प्रसादः। मनः प्रसादः कथं भवति, कथं वा भवेत् तद्विषये तथा अस्माभिः इदानीं किञ्चित् विमृष्टं। भावात्मकदृष्टिः मम उपयोगः अस्ति, आत्मनिविश्वासः, अहं किमपि कर्तुं शक्नोमि, मम पार्श्वे काचित् तु शक्तिः अस्ति एव, काचित् क्षमता अस्ति एव। कस्मिंश्चित् अपि विषये कुत्रचित् अपि आत्मचैतन्य द्वारा मम कुत्रचित् अपि सत्कार्येषु उत्तमेषु प्रसंगेषु प्रवृत्तिः भवति एव। तादृशः उत्तमः प्रसंगः के? ते अन्वेष्टव्याः। पुनः तदेव पूरयितुम् एव प्रवृत्तिः, तादृशप्रवृत्तिः भवति चेत् मनः प्रसीदति। मनः प्रसन्नतापूर्वकं प्रवृत्तिः भवति चेत् मानसं तपः तस्मिन् दिवसे तस्मिन् क्षणे आरभ्यते। विलम्बः कदापि नास्ति। जीवने कस्यचित् उत्तमकार्यस्य प्रारम्भविषये कदापि विलम्बः न गणनीयः। अद्य इदानीं सद्यः इतः आरभ्य उत्तमं चिन्तनम् आगतं चेत्, मनः तस्मिन् अनुरूपताम् अनुभवति चेत्, तस्मिन् कुत्रचित् यादृशी क्षमता सहजकर्म आचरितुं यादृशी क्षमता ईश्वरेण दत्ता अस्ति, तस्याः उपयोगः भवति चेत् मनः प्रसीदति, जीवनं सार्थक। तदेव सर्च फॉर मीनिंग, इट इज ए मीनिंगफुल लाइफ। सार्थकं जीवनं तदेव भवति, किमपि लक्ष्यम् आश्रित्य तत् प्रवर्तते चेत्। इदानीम् अपरम् एकम् उदाहरणं वदामि यत् इदानीं भवतु एकः प्रवाचकः अस्ति। प्रेरक प्रवाचकः भवन्ति खलु। तेषु एकः प्रायः 85 वर्षीयः अस्ति, अमेरिकादेशीयः। तेन एकं पुस्तकं रचितमस्ति। पुस्तकस्य नाम योर एरोनियस जोन्स। तस्य नाम अस्ति डेयर, YNW डेयर, अमेरिकन अस्ति। योर एरोनियस जोन्स। भवतः भ्रांति युक्तं क्षेत्रं, भ्रांतं क्षेत्रं, भवान् स्वयमेव भ्रांतियुक्तं क्षेत्रं रचयति, तस्मिन् क्षेत्रे पतति। अहो अहं पतितः अस्मि, किमपि कर्तुं न मम उपायः नास्ति इति तादृश खेदसूचकं वाक्यं वदति। स्वयमेव निर्मितं क्षेत्रं तदेव अस्ति। तत् किम् अस्ति? तत् अस्ति गतस्य विषये अनुशोचनम्। एकं क्षेत्रं भवानेव निर्माति। अहो एतत् किं जातं, किमर्थं जातम्, एतत् न अभविष्यत् चेत् उत्तमम् अभविष्यत्, किम् अभवत्, मया तु इष्टं नासीत्, किं जातम्, एतस्मिन् विषये अनुशोचना। यदि भवन्तः जानन्ति, एतत्तु भवन्तः स्वबुद्ध्या स्वविद्यया जानन्ति एव यत् तस्मिन् विषये कोऽपि उपायः नास्ति। पुनः रिसैकल् कर्तुं न शक्यते, पुनः पृष्ठभागं गन्तुं न शक्यते। तथापि वयं तत्रैव
भ्रमामः एका भ्रान्तिः स्वयमेव रचयामः गतस्य अनुशोचनां कृत्वा पुनः अग्रिमकाले आगामी भविष्यत्काले किं भविष्यति एतद् भविष्यति चेत् उत्तमं भविष्यति एतद् कदाचित् न भविष्यति चेत् किं भविष्यति मया उत्तमः अङ्कः मम उत्तमं पदं पदवी अर्थः न लभ्येत चेत् किं भविष्यति अथवा मम पुत्रः एवं न भविष्यति चेत् किं भविष्यति इत्यादि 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 बहु किमपि चिन्तनं कुर्मः यद्यपि वयं जानीमः स्पष्टमेव किमपि मम अधिकारः नास्ति अहं किमपि चिन्तयन् अस्मि मम पुत्रः एवं भूयात् एवं भूयात् एवं भूयात् अपरः किमपि भूयात् अपरः कोऽपि किमपि अपरं किमपि स्यात् तथा न स्यात् भिन्नं किमपि उत्तमं वा अनुत्तमं वा किमपि स्यात् तथापि सा एका भ्रान्तिः अन्या भ्रान्तिः अर्थात् भ्रान्तिमत् क्षेत्रद्वयं निर्माय तत्रैव विचरामः तत् कथ्यते एरोनियस् जोन्स् भ्रान्तियुक्तं क्षेत्रम् अस्माभिः निर्मितं तत् कृत्वा तत्र विचरामः तत् केवलं तत्र इदानीम् एषः अमेरिकीयजनः उक्तः अस्ति न पूर्वमेव गीतायाम् उक्तमस्ति यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् यः समे प्रियः जो न हृष्यति न द्वेष्टि पुनः न शोचति न काङ्क्षति गतासु न गतासुंस नानुशोचन्ति पंडिताः इति द्वितीय अध्याये उक्तमस्ति भगवता अनुशोचनं मास्तु लाभः नास्ति यज्जातं तज्जातम् इति सामान्यतः वयं वदामः किन्तु वास्तविक जीवने यदा एतादृशाः प्रसङ्गाः आगच्छन्ति तदा मूढाः भवामः तस्मिन् एव तस्यामेव भ्रान्तौ विचरामः इति भ्रान्तक्षेत्रं न शोचति न काङ्क्षति आकाङ्क्षा अपि अग्रे आकाङ्क्षा अपि भ्रान्तेः कारणम् अतः एतद्द्वयं स्वनिर्मितं भ्रान्तिवत् क्षेत्रं तत्र वयं विचरामः चेत् कुतः शान्तिः स्यात् अतः एतस्मात् क्षेत्रद्वयात् यः बहिः आगच्छति बहिः आगन्तुं शक्नोति बुद्ध्या अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते स एवं बहिः आगन्तुं शक्नोति चेत् तर्हि सः वीतराग भय क्रोधः यः सदा मुक्त एव सः मुक्तः भवति तस्य रागः न भवति लोभः भयं न भवति क्रोधः न भवति इदानीं भययुक्त वातावरणं वयं जीवामः किं भविष्यति किं भविष्यति किं भविष्यति कोरोना इति कारणेन अखिलं विश्वं इदम् आतङ्कितमस्ति आतङ्कस्य वातावरणमस्ति पुनः वयमपि भूयः तत् विचिन्त्य एव किं भविष्यति किं जातम् एतत् सर्वं जातं तत्र एवं किमर्थं जातम् इति एतस्मिन् एव क्षेत्रे भवामः चेत् तर्हि तत्र एव अस्माकं शान्तिः न प्राप्यते अतः तदर्थम् उक्तमस्ति ततः भिन्नम् आचरन्तः ये जनाः मुक्ताः ते भवन्ति इदानीम् अन्तिमचक्रे महोदयाः आत्मनः विषये सर्वम् आनन्दस्य विषयः आनन्दः कथं स्यात् तत्र मम विचारः द्विविधः उपायः नाम एकं तु जो मां पश्यति सर्वत्र सर्वं च मयि पश्यति इति एकत्वबोधः एकं सद्विप्रा बहुधा वदन्ति सर्वेपि एत् अन्यूनं कोरोना कारणेन अथवा एतादृश महामारी कारणेन अस्माकं एषः बोधः तु आगतः एव सर्वोऽपि मानवः एकः एव भवतु नाम चीनदेशीयः अथवा अमेरिकादेशीयः अथवा इटलीदेशीयः सर्वेपि असहायाः किमपि वैशिष्ट्यं कस्यापि नास्ति सः राष्ट्राध्यक्षः भवतु अथवा सामान्यः जनः भवतु सर्वेपि समानः समानरूपगुणग्राहिणः इति अतः सर्वेपि मानवाः समानाः इदानीं कुत्रचित् अस्माकम् कुकृत्यं कुत्रचित् पातयित्वा वयं विश्रान्तुं शक्नुमः तादृशं स्थानं कुत्रापि नास्ति सर्वमपि कुकृत्यं कुभक्षितं सर्वं किमपि अस्मान् नाशयितुं प्रभवति चेत् कोऽपि न अस्मान् रक्षितुं न तत्र भविष्यति महोदयाः अन्तिमे समयस्य न्यूनताकारणेन अशोकवाटिकायां द्वितीयः एकं तु एतत् अस्ति स्वपक्षतः एव तत् एतत् एकत्वदृष्टिः पुनः सर्वेषां कल्याणाय सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु
इति सर्वदृष्टिः सर्वकल्याण भावना सर्वशब्दे कोऽपि भवतु शिक्षितः अशिक्षितः सामान्य धनः धनी वा निर्धनः वा सर्वेपि। अन्तिमे वदामि अशोकवाटिकायां सीता भगवती सीता आसीत् पीडिता असहाया दुःखकातरा आतंकिता आसीत् तस्याः या स्थितिः सा स्थितिः एवं सा स्थितिः अस्वस्था स्थितिः तस्याः विपरीततया पश्यामः चेत् सा स्थितिः स्वस्था स्थितिः। सा कीदृशी स्थितिः आसीत् तस्याः कतिपयानि उपमानानि वाल्मीकि आदिकविना दत्तानि सन्ति। सा वदति अस्वास्थ्यं तत्र सा निपतिता तत्र संदिग्धा स्मृतिः वा आसीत् संदिग्धा स्मृतिः अर्थात यदा स्मृतिः संदिग्धा भवति तदा अस्वास्थ्यं भवति इति तस्य निष्कर्षः अयम्। अर्थात कुत्रापि स्मृतिः संदिग्धा न स्यात् एकः पक्षः। द्वितीयं निपतिता रिद्धिः वा आसीत् सा सीता निपतिता रिद्धिः वा आसीत् अर्थात कुत्रापि कदापि रिद्धिः निपतिता न स्यात् चेत् स्वास्थ्यं भविष्यति। सा अस्वस्था आसीत् एषा न भविष्यत् चेत् तस्याः स्वास्थ्यम् अभविष्यत्। तथैव रिद्धिः निपतिता न स्यात् चेत् स्वास्थ्यं भविष्यति। पुनः विहता श्रद्धा सा विहता श्रद्धा एव आसीत् श्रद्धा विहता न स्यात्। इदानीं श्रद्धा नष्टा भवति सर्वत्र श्रद्धा विहता भवति चेत् अस्वास्थ्यं प्राप्नोति। अतः श्रद्धा कदापि विहता न स्यात् इति एतेन व्याजेन आदिकविः अस्मान् वदति सूचयति इति एतेन स्वास्थ्यं साधयितुं शक्यते इति अहं मन्ये। मम विमर्शः एषः। पुनः प्रतिहता आशा एव आसीत्। आशा प्रतिहता भवति चेत् कीदृशी स्थितिः भवति वयं जीवने जानीमः। आशा कदापि प्रतिहता न स्यात्। आशा इदानीम् आशा अस्ति चेत् वयं सानन्दं कथमपि प्रयासं कृत्वा सर्वैः मिलित्वा जीवामः आचरामः एव संक्षेपेण एव लॉकडाउन मध्ये स्थित्वा एव वयम् आशायुक्ताः भवामः चेत् सर्वापि सर्वमपि सिद्धं भवति। अतः आशा कदापि प्रतिहता न स्यात्। सीता तत्र प्रतिहता आशा इव आसीत् तथा न स्यात् चेत् स्वास्थ्यं भविष्यति। किञ्च कलुषिता बुद्धिः स्यात् बुद्धिः सा आसीत्। सा सीता अशोकवाटिकायां कलुषिता बुद्धिः आसीत्। बुद्धि कलुषिता एव अर्थात कदापि बुद्धि कलुषिता न स्यात्। एतत् किं भविष्यति एतत् किं भविष्यति एतत् किम् अस्ति बुद्धि कलुषिता न स्यात् इति आदिकवेः सूचना संकेतः एषः स्वास्थ्यस्य विषये इति मम विमर्शः। अभूतेन अपवादेन निपतिता कीर्तिः इव आसीत्। अभूतेन अपवादेन निपतिता कीर्तिः एतादृश अपवादेन निपतिता न स्यात्। मनुष्यः ईश्वरस्य उत्तमा सृष्टिः। अतः उत्तमं कार्यं क्रियते चेत् कीर्तिः जीवति कीर्तिः प्रसरति। तादृश अपवाद द्वारा कीर्तिः कस्यापि अपकीर्तिः न स्यात् निपतिता न स्यात्। किञ्च संस्कारणहीना अर्थान्तरं गता वाग् एव सा आसीत्। संस्कारः नास्ति चेत् वाची सा वाक् अर्थहीना भवति अर्थान्तरं प्रति गच्छति। अर्थान्तरं गच्छति कदा तदा संस्काररहिता वाक् भवति। सर्वेपि शब्दाः स्त्रीलिङ्गे विद्यमानाः सन्ति। रिद्धिः सिद्धिः आशा कीर्तिः बुद्धिः इति भगवत्याः सीतायाः उपमानरूपेण। इदानीं ते शब्दाः एव अस्माकमपि स्वास्थ्यस्य कृते उपमानभूताः भवितुम् अर्हन्ति। अर्थात् बुद्धिः संस्कारेण युक्ता वाक् तथा प्रसरति संस्कारेण युक्तता कारणेन अर्थं बोधयति। तादृश स्थितिः अस्माकम् आगमिष्यति तेन स्वास्थ्यम् आगमिष्यति। महोदयाः इदानीम् एतस्मिन् विषये यथा मम एवं विवर्षबुद्धिः संक्षेपेण एव अर्थात् स्वबुद्ध्या सामान्यबुद्ध्या एवं किञ्चित् भिन्नतया
इदानीं साम्प्रतिककालस्य प्रसङ्गं मनसि निधाय एतेपि विषयाः अर्थात् संस्कृतेन, संस्कृतभाषया, संस्कृतवाङ्मयेन कथं शारीरिक तृप्तिः, प्राणानां तृप्तिः, मनसः शान्तिः, आत्मनः आनन्दः अवगन्तुं प्राप्तुं शक्यते। तादृशविमर्शः, भूयान् विमर्शः अस्माकं शास्त्रेषु विद्वद्भिः, आचार्यैः, ऋषिभिः सर्वैः तैः बहु सुचिन्तिततया भिन्न भिन्न उपायैः, भिन्न भिन्न शब्दैः, वर्णना विशेषैः तत्सर्वं विमृष्टमस्ति। अतः मया न उच्यते संस्कृतेन एव सर्वमस्ति, सर्वं साध्यं भविष्यति इति, किन्तु संस्कृते बाहुल्यमस्ति। बहु तथा उपकरणानि सन्ति, साधनानि सन्ति, यैः अस्माकं जीवनं स्वस्थं भवितुम् अर्हति। स्वस्थतायाः कृते सर्वेपि विषयाः शरीरदृष्ट्या, मनसः दृष्ट्या, आत्मनः दृष्ट्या कथं व्याप्तिः भवेत्, कश्चित् तथा व्याप्तः भवितुम् अर्हति येन सः महापुरुषः भवति। एतस्मिन्नेव मनुष्यशरीरे महापुरुषाः, दिव्यात्मानः आगताः सन्ति। अतः एतदेव शरीरं सर्वथा उपयोगी, सर्वथा विश्वासयुक्तं भवेत्। एतेनैव शरीरेण इदानीमेव सद्यः एव सहजं कर्म कर्तुं मया प्रभवितव्यम् इति एतादृशसङ्कल्पः भवति चेत् संस्कृत वाङ्मयगत यत् स्वास्थ्यविषयकम् अनुचिन्तनं सूक्ष्मतया, भिन्नतया, अपरव्याजेन, भिन्न भिन्न चरित्रमुखेन अस्माकं पुरतः दैत्यः केवलं शुम्भदैत्यः नासीत्। शुम्भदैत्यः एव इदानीमपि एकः दैत्यः प्रसरति। दैत्यः किं करोति? अनिष्टम् आचरति, हिताहितं न पश्यति, उत्तमम् अनुत्तमं न पश्यति, निरीहान् जनान् मारयति, ताडयति, हन्ति। तादृशदैत्यः एव प्रसरन् अस्ति एषः कीटाणुः, कोरोना नामधेयः। तस्य हननं भवति चेत्, निराकरणं भवति चेत् जगत् स्वास्थ्यम् अतीवाप इति पंक्तिः इव जगत् स्वस्थताम् अवाप्स्यति एव। एषः अस्माकं विश्वासः, एतत् अस्माकं सार्थकं लक्ष्यं। दिस् इज द सर्च फॉर मीनिंगफुल लाइफ, फॉर सर्च फॉर मीनिंगफुल लाइफ, सार्थकं जीवनं, लक्ष्ययुक्तं जीवनं तद् वयं साधयामः चेत् अस्माकं एतानि शास्त्राणि, एतानि चिन्तनानि अस्माकं जीवने अतीव उपयोगिनी भवितुम् अर्हन्ति इति विमृश्य भवतां समेषां कृते भूयः भूयः कार्तज्ञं विज्ञाप्य भवन्तः महता धैर्येण यत्किमपि मया स्वल्पबुद्ध्या किमपि विमृष्टं, शुद्धं वा अशुद्धं वा यत्किमपि मया उक्तं तद् यत्किमपि ग्राह्यं तत्तु आर्षमेव सर्वं, गुरुणामेव सर्वं, तेषामेव, मम किमपि तत्र किमपि नास्ति। यत्किमपि अशुद्धं वा अनिष्ट, यत्किमपि अनुपयुक्तं वा उक्तं तद् मया मम अल्पबुद्ध्या हीनबुद्धिकारणेन स्यात् इति मत्वा तस्मिन् विषये मां भूयः भूयः मम विषये क्षमां प्रदातुं भवन्तः प्रभवन्तु इति सम्प्रार्थ्य विरमामि। धन्यवादः। नमो नमः।